श्रीमहालक्ष्म्या प्रवक्ष्यामि कवचं सर्वकामदम् सर्वपापप्रशमनं दुष्टव्याधिविनाशनम् ग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनम् दुष्टमृत्युप्रशमनं दुष्टदारिद्र्यनाशनम् पुत्रपौत्रप्रजननं विवाहप्रदमिष्टदम् चोरारिहारि जपता अखिलेप्सितदायकम् सावधानमना भूत्वा शृणुत्वं सुखसत्तम अनेकजन्मसंसिद्धिलभ्यं मुक्तिफलप्रदम् धनधान्यमहाराज्य सर्वसौभाग्यकल्पकम् सकृत्स्मरणमात्रेण महालक्ष्मी प्रसीदति। क्षीराब्धिमध्ये पद्मानां कानने मणिमण्डपे तन्मध्ये सुस्थितां देवीम् अनीशि जनसेविताम् सुस्नाता पुष्पसुरभि कुटिलालकबन्धना पूर्णेन्दुबिम्बवदना अर्धचन्द्रललाटिका इन्दीवरेक्षणा कामक्रोधं डभ्रुवमीश्वरम् तिलप्रसव संस्पर्धिनाशिका अलङ्कृतां श्रियम् कुन्दकुट्मलदन्ताळिं बन्धूकाधरपल्लवा दर्पणाकार विमलकपोल द्वितयोज्ज्वला रत्नताटङ्क कलितकर्णद्वितय सुन्दरा माङ्गल्याभरणोपेता कम्बुकण्ठीं जगत्प्रसूं तारहारि मनोहारि कुचकुम्भविभूषिता रत्नाङ्गदादि ललित करपद्मचतुष्टया कमले च सुपत्राढ्ये ह्यभयं दधतीं वरम् रोमराजि कलाचारु भुग्ननाभितलोदरिम् पट्टुवस्त्रसमुद्भासि सुनितं वादिलक्षणा काञ्चनस्तम्भ बिभ्राज द्वरज्यानूर्शोभिता स्मरकहलिका गर्वहारि जङ्घां हरिप्रियां कमठी पृष्ठु सदृशपादाभ्यां चन्द्रिसन्निभा पङ्कजोदरलावण्य सुन्दराङ्घ्रितलां श्रियां सर्वाभरणसंयुक्तां सर्वलक्षणलक्षितां पितामह महाप्रीतां नित्यतृप्तां हरिप्रियां नित्यं कारुण्यललितां कस्तूरीरेपिताङ्गिकां सर्वमन्त्रमयीं लक्ष्मीं श्रुतिशास्त्रस्वरूपिणी परब्रह्ममयीं देवी पद्मनाभकुटुम्बिनी यावं ध्यात्वा महालक्ष्मीं पठेत्तत्कवचं परम् यावं ध्यात्वा महालक्ष्मीं पठेत्तत्कवचं परम्। श्रीमहालक्ष्म्या प्रवक्ष्यामि कवचं सर्वकामदम् सर्वपापप्रशमनम् दुष्टव्याधिविनाशनम् ग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनम् दुष्टमृत्युप्रशमनम् दुष्टदारिद्र्यनाशनम् पुत्रपौत्रप्रजननं विवाहप्रदमिष्टदम् चोरारिहारि जपता अखिलेप्सितदायकम् सावधानमना भूत्वा शृणुत्वं सुखसत्तम अनेकजन्मसंसिद्धिलभ्यं मुक्तिफलप्रदम् धनधान्यमहाराज्य सर्वसौभाग्यकल्पकम् सकृत्स्मरणमात्रेण महालक्ष्मी प्रसीदति। क्षीराब्धिमध्ये पद्मानां कानने मणिमण्डपे तन्मध्ये सुस्थितां देवी अनीशि जनसेविता सुस्नाता पुष्पसुरभि कुटिलालकबन्धना पूर्णेन्दुबिम्बवदना अर्धचन्द्रललाटिका इन्दीवरेक्षणा कामक्रोधं डभ्रुवमीश्वरम् तिलप्रसव संस्पर्धिनाशिका अलङ्कृतां श्रियम् कुन्दकुट्मलदन्ताळिं बन्धूकाधरपल्लवा दर्पणाकार विमलकपोल द्वितयोज्ज्वला रत्नताटङ्क कलितकर्णद्वितय सुन्दरा माङ्गल्याभरणोपेता कम्बुकण्ठीं जगत्प्रसूं तारहारि मनोहारि कुचकुम्भविभूषिता रत्नाङ्गदादि ललित करपद्मचतुष्टया कमले च सुपत्राढ्ये ह्यभयं दधतीं वरम् रोमराजि कलाचारु भुग्ननाभितलोदरिम् पट्टुवस्त्रसमुद्भासि सुनितं बादिलक्षणा काञ्चनस्तम्भ बिभ्राज द्वरज्यानूर्शोभिता स्मरकहलिका गर्वहारि जङ्घां हरिप्रियां कमठी पृष्ठु सदृशपादाभ्यां चन्द्रिसन्निभा पङ्कजोदरलावण्य सुन्दराङ्घ्रितलां श्रियां सर्वाभरणसंयुक्तां सर्वलक्षणलक्षितां पितामह महाप्रीतां नित्यतृप्तां हरिप्रियां नित्यं कारुण्यललितां कस्तूरीरेपिताङ्गिकां सर्वमन्त्रमयीं लक्ष्मीं श्रुतिशास्त्रस्वरूपिणी परब्रह्ममयीं देवी पद्मनाभकुटुम्बिनी यावं ध्यात्वा महालक्ष्मीं पठेत्तत्कवचं परम् यावं ध्यात्वा महालक्ष्मीं पठेत्तत्कवचं परम्। महालक्ष्म्या प्रवक्ष्यामि कवचं सर्वकामदम् सर्वपापप्रशमनं दुष्टव्याधिविनाशनम् ग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनम् दुष्टमृत्युप्रशमनं दुष्टदारिद्र्यनाशनम् पुत्रपौत्रप्रजननं विवाहप्रदमिष्टदम् चोरारिहारि जपता अखिलेप्सितदायकम् सावधानमना भूत्वा शृणुत्वं सुखसत्तम अनेकजन्मसंसिद्धिलभ्यं मुक्तिफलप्रदम् धनधान्यमहाराज्य सर्वसौभाग्यकल्पकम् सकृत्स्मरणमात्रेण महालक्ष्मी प्रसीदति। क्षीराब्धिमध्ये पद्मानां कानने मणिमण्डपे तन्मध्ये सुस्थितां देवीम् अनीशि जनसेविताम् सुस्नाता पुष्पसुरभि कुटिलालकबन्धना पूर्णेन्दुबिम्बवदना अर्धचन्द्रललाटिका इन्दीवरेक्षणा कामक्रोधं डभ्रुवमीश्वरम् तिलप्रसव संस्पर्धिनाशिका अलङ्कृतां श्रियम् कुन्दकुट्मलदन्ताळिं बन्धूकाधरपल्लवा दर्पणाकार विमलकपोल द्वितयोज्ज्वला रत्नताटङ्क कलितकर्णद्वितय सुन्दरा माङ्गल्याभरणोपेता कम्बुकण्ठीं जगत्प्रसूं तारहारि मनोहारि कुचकुम्भविभूषिता रत्नाङ्गदादि ललित करपद्मचतुष्टया कमले च सुपत्राढ्ये ह्यभयं दधतीं वरम् रोमराजि कलाचारु भुग्ननाभितलोदरिम् पट्टुवस्त्रसमुद्भासि सुनितं वादिलक्षणा काञ्चनस्तम्भ बिभ्राज द्वरज्यानूर्शोभिता स्मरकहलिका गर्वहारि जङ्घां हरिप्रियां कमठी पृष्ठु सदृशपादाभ्यां चन्द्रिसन्निभा पङ्कजोदरलावण्य सुन्दराङ्घ्रितलां श्रियां सर्वाभरणसंयुक्तां सर्वलक्षणलक्षितां पितामह महाप्रीतां नित्यतृप्तां हरिप्रियां नित्यं कारुण्यललितां कस्तूरीरेपिताङ्गिकां सर्वमन्त्रमयीं लक्ष्मीं श्रुतिशास्त्रस्वरूपिणी परब्रह्ममयीं देवी पद्मनाभकुटुम्बिनी यावं ध्यात्वा महालक्ष्मीं पठेत्तत्कवचं परम् यावं ध्यात्वा महालक्ष्मीं पठेत्तत्कवचं।